पतिं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशुनां पतिं। वन्दे सूर्यशशाङ्कबलिनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् ॐ मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय शर्वाय महादेवाय ते नमः नमस्ते भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय श्रीकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय महादेवाय नमः ॐ नमः शम्भवाय च मयोपवाय च नमः शङ्कराय च नमः शिवतराय च ॐ निरङ्कं यजामहे सुगन्धिं पुष्यवर्धनं पूर्वारुपमेव बन्धनान् मृत्योन्मुक्ष्य मामृतान् नागेन्द्रहाराय त्रिलोचन अलिलचन्दनचर्चिताय